श्री बगला प्रत्यंगिरा कवचम् अस्य श्री बगला प्रत्यंगिरा श्रीबगलाप्रत्यङ्गिरामन्त्रस्य नारदऋषिः तिष्ठुप्छन्दः प्रत्यङ्गिरा देवता ह्लीं बीजं हूं शक्तिः ह्रीं कीलकं मम शत्रुनाशने विनियोगः मन्त्रः ॐ प्रत्यङ्गिराय नमः प्रत्यङ्गिरे सकलकामान् साधया मम रक्षां कुरु कुरु सर्वान् शत्रून् खादय खादय मारय मारय घातय घातय ॐ ह्रीं फट् स्वाहा कवचम् भ्रामिणि स्तम्भिणि देवी क्षोभिणी मोहिनी तथा संहारिणी द्राविणी चा जुम्बिणी रौद्ररूपिणी इत्यष्टौ शक्तयो देवे शत्रुपक्षे नियोजितः धारयेत् कण्ठदेशे च सर्वशत्रुविनाशिनी ॐ ह्रीं भ्रामिणी मम शत्रून् भ्रामय भ्रामय ॐ ह्रीं स्वाहा ॐ ह्रीं स्तम्भि मम शत्रून् स्तम्भय स्तम्भय ॐ ह्रीं स्वाहा ॐ ह्रीं क्षोभिणी मम शत्रून् क्षोभय क्षोभय ॐ ह्रीं स्वाहा ॐ ह्रीं मोहिनी मम शत्रून् मोहय मोहय ॐ ह्रीं स्वाहा ॐ ह्रीं संहारिणी मम शत्रून् संहारय संहारय ॐ ह्रीं स्वाहा ॐ ह्रीं द्राविणी मम शत्रून् द्रावय द्रावय ॐ ह्रीं स्वाहा ॐ ह्रीं जृम्बिणी मम शत्रून् जृम्भय जृम्भय ॐ ह्रीं स्वाहा ॐ ह्रीं रौद्री मम शत्रून् सन्तापय सन्तापय ह्रीं स्वाहा फलश्रुति इयं विद्या, विद्या सर्वशत्रुणि वारिणी धारिता साधकेन्द्रेण दुष्टान् विनाशयेत् त्रिसन्ध्यमेकसन्ध्यम् वायः पठेत् स्थिरमानसः न तस्य दुर्लभं लोके कल्पवृक्ष इव स्थितः यं यं स्पृशति हस्तेन यं यं पश्यति चक्षुषा स एव दासतां याति सारात्सारामिमं मनुम् इति श्रीरुद्रायमले शिवपार्वतीसंवादे श्री कवचम्